तेजः पुञ्जधरां श्रेष्ठां ध्यायाद् बालकुमारिकाम् ओङ्कारलक्ष्मीरूपेण विष्णोर्हृदयम् व्ययम् विष्णुमानन्दमध्यस्थं ह्रीङ्कारबीजरूपिणी ॐ क्लीं अमृतानन्दभद्रे सद्य आनन्ददायिनी ॐ श्रीं दैत्यभक्षरदां शक्तिमालिनी शत्रुमर्दिनी प्रकाशिनी देवी शुभकारिणी ब्राह्मी च वैष्णवी भद्राकारिकारक्तशा आकारब्रह्मरूपेण ओङ्कारं विष्णुमव्ययम् लक्ष्मी, लक्ष्मीलक्ष्म्यलक्ष्मी नमोऽस्तु ते सूर्यकोटिप्रतीकाशं चन्द्रकोटिसमप्रभं तन्मध्ये निकरे सूक्ष्मं ब्रह्मरूपव्यवस्थितम् ओङ्कारपरमानन्दं क्रियते सुखसम्पदा सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके प्रथमे त्र्यम्बिका गौरी द्वितीये वैष्णवी तथा तृतीये कमला प्रोक्ता चतुर्थे सुरसुन्दरी पञ्चमे विष्णुपत्नी च षष्ठे च वैष्णवी तथा सप्तमे च वरारोहा अष्टमे वरदायिनी अवमे खड्गत्रिशूले दशमे देवदेवता एकादशे सिद्धिलक्ष्मीर्द्वादशे ललितात्तिका ये तत्स्तोत्रं पठन्तस्त्वां स्तुवन्ति भुवि मानवाः सर्वोपद्रवमुक्तास्ते नात्र कार्याविचारणा एकमासं का द्विमासं वा त्रिमासं च चतुर्थकम् पञ्चमासं च षण्मासं त्रिकालं यः पठेन्नरः ब्राह्मणाः क्लेशतो दुःखदरिद्राभयपीडि जन्मान्तर जन्मान्तरसहस्रेषु मुच्यन्ते सर्वक्लेशः अलक्ष्मीर्लभते लक्ष्मीमप्रुतः पुत्रमुत्तमं धन्यं यशस्यमायुष्यं वह्निचौरभयेषु च शाकिनीभूतवेताल पातके। राजद्वारे महाघोरे संग्रामे रिपुसंकटे सभास्थाने स्मसाने चकारागे हारिवन्धने अशेषभयसम्प्राप्तौ सिद्धिलक्ष्मीं जपे नरः ईश्वरेण कृतं स्तोत्रं प्राणिनां हितकारणम् स्तुवन्ति ब्राह्मणा नित्यं दारिद्र्यं न च वर्धते या स्त्रीपद्मवने कदम्बशिखरे राजगृहे कुञ्जरे श्वेते चाश्वयुते वृषे च चा युगणे यज्ञे च यूपस्थिते शङ्खे देवकुले नरेन्द्र भवनी तटे गोकुले सा श्रीस्तिष्ठतु सर्वदा मम गृहे भूयास्तदा निश्चला ब्राह्मीं च वैष्णवीं भद्रां षड्भुजां च चतुर्मुखा त्रिनेत्रां च त्रिशूलां च पद्मचक्रगदाधरां पीताम्बरधरां देवीं नानालङ्कारभूषितां तेजः कुञ्जधरां श्रेष्ठां ध्यायाद्बालकुमारिका